ओम श्री गुरुभ्यो नमः। हरिः ओम। आगमार्थं तु देवानां गमनार्थं तु रक्षतां कुरुघण्टारवन्नित्यं देवताह्वानलाञ्छनम् एष रक्षोहर श्रीमान्तर्वासविनाशनः अनेन घण्टामभ्यर्च्य वारयेत्तामरोहरं देहो देवालयः प्रोक्तो जीवो देवस्सदाशिवः त्यजेरज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तो जलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलसति स्तम्भैश्च हैमेषुवैः दारीश्चामररत्तराजहसिते शोभावहेर्मण्डितेः तत्रान्नीरविचित्रशङ्कतफलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टपयुते विद्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तर्भोभावकं माणिक्योज्ज्वलदीपदीप्तिरचते लक्ष्मीविलासात्परं ध्यायेर्मण्टपवर्तनेषु कलशै एवं साधका मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ॐ पूर्वद्वारे द्वारश्रीमहाधात्रेर्विधात्रेर्वः दक्षिणद्वारे द्वारश्रीमहाचन्दात्मवृतन्दार्वः पश्चिमद्वारे द्वारश्रीमहाजयाजपाजयार्वः उत्तरद्वारे द्वारश्रीमहाशङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशैरगुरुपारम्यक्रमेण स्वगुरुपादां पुजं यावत्तावत् प्रणौमि। आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसने विनियोगः प्रत्युत्वया त्रिशालोकादेवित्वमुष्टुनादृता पञ्चधारयमान् देवी पवित्रं गुरुडासनं कूर्मासनाय नमः। अपसर्पन्ते भूता ये भूता भूपि संस्थिताः ये भूता विघ्नकर्तारस्तेन शत्रुवाचिनः तीक्ष्णतमष्ट्रमहाकायाकल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मसमारभे। ओं क्षं रं लं यं अस्त्राय फट्। ओं गुरुभ्यो नमः। गङ्गणपतये दुर्गाजीर्माक्षं क्षेत्रपालान्वसं सरस्वतीर्मापं परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवहं महाञ्जनोन्तपः ओं सत्यम्। ओमापो ज्योतिरसोपदं ब्रह्मभूर्भुवस्वरोम्। ओं नमो नारायणाय। गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथि तच्छञ्जोरावृणी भयगातुं यज्ञाजागातुं यज्ञप्रजयैमे स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातुभयशतं षण्णोऽस्तु द्विपदे एषं चतुष्पदे। ओं शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्पदाः उक्षौ तथागणा सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदोऽख्यधर्मणः अङ्गैश्च शैला सर्वे कलहन्तुभाषिताः अत्र गायत्री सावित्री शान्तपुष्टिकरी तथा आयान्तु मम देहस्य दुरितक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदानदाः गङ्गे च वने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। आत्मने नमः। अन्तरात्मने परमात्मने नमः। गन्धपुष्पाक्षत धूपदीप नैवेद्य नमस्कारादिपचार पूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं ऋषि भव ठम् अमृती भव शङ्खं चन्द्रार्कदैवत्यं मध्ये प्रणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुत्महे पद्मगर्भाय देवहि तन्न शङ्खप्रचोदयात् पाञ्चजन्यायुत्महे पद्मगर्भाय देवहि तन्न शङ्खप्रचोदयात् पाञ्चजन्यायुत्महे पद्मगर्भाय देवहि तन्न शङ्खप्रचोदयात्। शङ्खतीर्थं कलशोदकेन निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य तन्तोजं भ्रापितं केशवोपरि अङ्गरग्नमनुष्याणां ब्रह्महत्यायुतं दहेत्। भूदीपदेवीरूपस्थं कर्मसाह्येषु विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत्त्वं सुचिरो भव। दीपाधारजन्त्रार्वः महालक्ष्मीर्माषोडशोपचारपूजा समर्पयामि। करिष्यमाणकर्मणः निर्विघ्नैर्परिमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। हस्ते दूर्वाक्षतां गृहीत्वा ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहित महागणाधीश्वराय नमः। ध्यानं समर्पयामि। आवाहनं पाद्यं अर्घ्यम् आचमनं स्नानं धूपं पूजां करिष्ये। ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेजस्रवदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। साध्यं त्रिवक्त्रं युक्तं मन्दिरा ज्योतिषं मया
दीपं ग्रहाण देवेशा त्रैलोक्यतिमिरापः उद्दीप्यस्तनाथवेदोपघ्नरर्भव अशोकश्च मह्यमावः जीवनं च दिशो दिशा दीपं दर्शयामि नैवेद्यार्थे विश्वामित्रर्षिः गायत्री छन्दस्विधादेवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहे धियो यो नः प्रचोदयात् अमृती भव सत्यं त्वर्ते रदन्त्वास्तेरवर्षञ्चामि महागणाधीष्टनार्वा नैवेद्यार्थे इदं कदली फलं महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्मृति स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा अपानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्ष्यतां मध्ये मध्ये अमृतमानीयं समर्पयामि समर्पित कदली फलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिनामजगं हितेने विनामसे रामश्वं पोषयित्वा श्रोमणातीर्षे क्षेत्रमालाय नमः वास्तो अष्पदे प्रतिजानी ह्यस्मान् स्वावेशो नमीवो भवानः यत्त्वेमहे प्रतिदन्नो जुहस्वसन्न एतद्विपदेशन्पदे मीवहावास्तो अष्पदे विश्वारूपाण्या विशन् सखा आसुषे वेदिनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि सकलाराधनईश्वर्चितमस्तु सुमुखश्चैकदन्तश्चाकपिलो गजकर्णकः लम्बोदर्श्च विगडो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशीतानि नामानि पठेत् शृणुयादपि विद्यारंभे विवाहे प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवानि षष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य दक्षिणाजने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे अद्याष्टम्यां तिथौ वारवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षि मृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः मंजुला वि उषा नाम्न्याः अश्विनी नक्षत्रे मेषराशौ जातायाः हिमाश्री नाम्न्याः पुष्या नक्षत्रे कर्काटकराशौ जातायाः लक्षित गौड यंजी नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातस्य सुधाराणी नाम्न्याः पूर्वा नक्षत्रे सिंहराशौ जातायाः सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विध फलपुरुषार्थसिद्ध्यर्थं समस्तविध सौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिक भक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने पार्धकेषु च जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरोप्य परुस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्यागतारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादिनिषिद्धभक्षण निमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संगलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानां एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थं आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमान वर्तिष्यमाण समस्त रोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थं इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशय फलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थं
आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसार सिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थं अतिरुद्र महायागं महाप्रायश्चित्त मंगल शिवाराधनम् आचार्य द्वारा कारयिष्ये। निर्विघ्नेन परिसमाप्त्यर्थं वेदोक्त गणपति प्रार्थनं करिष्ये। ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्फुरम्बोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। ओम शांति शांति शांति। प्रार्थनां समर्पयामि। ओम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराज त्रिशीपते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्द्राणां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेति जगतां पतये नमो नमो रुद्राजात्ताविने क्षेत्राणां पतये नमो नमः सीताजाहंजाजवनानां पतये नमो नमो रोहिताजस्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजातकक्षाणां पतये नमो नमो भुवन्तजे पारिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते पत्नीनां पतये नमो नमः स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः चतुभाय निषङ्गिणे स्तेनातां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे प्रचनायारण्यातां पतये नमो नमः श्रिकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषणे गिरिजनाय कुरुञ्चानां पतये नमो नमः इषुमद्भ्यो तन्वाविभ्यष्टवो नमो नमः आत्मानेभ्यः प्रतिदधानेभ्यष्टवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यष्टवो नमो नमो सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यष्टवो नमो नमस्तिष्ठद्भ्यो भावद्भ्यष्टवो नमो नमः सभाभ्यस्सभापतिभ्यष्टवो नमो नमो अश्वेभ्योऽश्वपतिभ्यष्टवो नमः नम आव्याधिनीभ्यो विद्यन्तेभ्यष्टवो नमो नमः उगणाभ्यस्त्रिगंहतेभ्यष्टवो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यष्टवो नमो नमो व्रातेभ्यो व्रातपतिभ्यष्टवो नमो नमो गणेभ्यो गणपतिभ्यष्टवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यष्टवो नमो नमो महद्भ्यः क्षुल्लकेभ्यष्टवो नमो नमो रथेभ्यो रथेभ्यष्टवो नमो नमो रथेभ्यो रथपतिभ्यष्टवो नमो नमस्तेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यष्टवो नमो नमस्तक्षभ्यो रथकारेभ्यष्टवो नमो नमः पुरारेभ्यः कर्मारेभ्यष्टवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टवो नमो नमः इषकृद्भ्यो धन्वकृद्भ्यष्टवो नमो नमो मृगजुभ्यश्वनिभ्यष्टवो नमो नमः स्वभ्यष्टपतिभ्यष्टवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिबिकङ्ठाय च नमः कवर्दिने च विद्युत्पगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिपिष्टाय च नमो नीधुस्तमाय च सुमरे च नमो ह्रस्वाय च मापनाय च नमो बृहते च वृषीजसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चातिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्व्याय च वस्तुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुपेनाय च आशुपथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रीमते च नमस्ते च शवे च जुघने च नमः स्वायुधाय च
सुधन्वने नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वृत्याय च नमो वर्षाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्रजाय च च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवथाय च दूरेवथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाष्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगंशिलाय च क्षरणाय च नमः कवर्धने च पुलस्तजे नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाग्व्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सौम्याय च नमः प्रण्याय च पर्णहृद्याय च नमो पुरमाणाय च भिक्षते च नमः आक्षिदते च प्रक्षिदते च नमो किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो जन्मत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः ॐ शान्तिः ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागुं सहस्रजोतने वसन्वारिन्मसि ॐ भूर्भुवस्वरों साम्ब सदाशिवरुद्राय नमः आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रपञ्चम उतोदशभे नमः नमस्ते अस्तुषन्वने बाहुभ्यां तते नमः यात ईशु शिवतमा शिवं बभूवते तनुः शिवाशरव्या जातपतजातो रुद्रमडजा याते रुद्रशिवा तनूरहोरापापकाशने तजानस्त्रवाशन्तमजा गिरिशन्ताभिजाकशीः यामिषुङ्गिरिशन्तहस्ते भवृषस्तवे शिवाङ्गिरित्रतां कुरुमाहिकुं पुरुषं जगत् शिवे नवतसात्वागिरीशाच्छावदामसि यथा नः सर्वमिज्जगरजक्ष्मकं सुमना असत् अध्यवोतदधि भक्ता प्रथमो दैव्योऽभिषग अहेगश्च सर्वाञ्जम्भयन् सर्वा अष्टजातुधाञ्जः असौ यस्ताम्रो अरुण उत बभ्रुसुमङ्गलः ये ते मागं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानिधदिष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुते अथोजे अस्य सत्त्वारोहन्तेभ्यो करन्नवः प्रमुञ्च धन्मनस्त्वमुभजोरारत्निजोर्द्यां याश्च ते हस्त इषवः पराता भगवोप अभतत्यधनुस्तगं सहस्राक्षसते शुभे निशीर्यशल्यानां मुखा शिवो न सुमना भव विद्यन्धनुः कवर्दिनो विशल्यो बाणवागम् उत अनेशन्दस्येषम आपुरस्य निषङ्गतिः याते हेतर्मीषुष्टमहस्ते बभूवते धनुः तजास्मान् विश्वतस्त्वमजक्ष्मणा परिभुजा नमस्ते अस्त्वायुधा जाना तदायुष्णवे उभाभ्यामृते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्तो विश्वतः अथो य ईशुधिस्तवारे अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेताञ्जेतिशान्तवरते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतजे नमो नमस्तस्मिञ्जराय त्रिशीपते पथीनां पतजे नमो नमो बभ्रुजाय विव्याधिनेन्नानां पतजे नमो नमो हरिकेशायोपवीतिने पुष्टानां पतजे नमो नमो भवस्य हेत्यै जगतां पतजे नमो नमो रुद्राय तदाविने क्षेत्राणां पतजे नमो नमः श्रोतायाञ्जायुनानां पतजे नमो नमो रोहिताय पतजे वृक्षाणां पतजे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतजे नमो नमो भुवन्तजे वारिवस्कृताय औषधीनां पतजे नमो नमः उच्चैर्घोषाय क्रन्दजते पत्तीनां पतजे नमो नमः कृष्णवीताय धावते सत्त्वनां पतजे नमः नमः सहमानाय व्याधिना व्याधिनीनां पतजे नमो नमः कुकुमाय
निषङ्गिणे स्तेनानां पतते नमो नमो निषङ्गिण इषुतिमते तस्कराणां पतते नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतते नमो नमो निचैरवे परिचरायारण्यानां पतते नमो नमः श्रकाभिभ्यो जिगागं वद्भ्यो मुष्टदां पतते नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतते नमो नमः उष्णीषणे गिरिचराजकुलिञ्चानां पतते नमो नमः इषुमद्भ्यो तन्वाभिभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्च जानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च ओ नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तवो नमः नम आव्याधिनीभ्यो विद्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्तगुंहतेभ्यस्तवो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यस्तवो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तवो नमो नमः इषकृद्भ्यो तन्मकृद्भ्यस्तवो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेताय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मीषुत्तमाय शेषपदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीयते च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्रजाय च शेभ्याय च नमः ऊर्व्याय च वस्मन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च अपगद्भाय च नमो जघन्याय च बुद्धिजाय च नमः स्तोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आसुरथाय च नमः शूराय च भिन्दते च नमो ब्रह्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे च श्रुतिमते च नमस्तीक्ष्णे च वेतायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैहन्ताय च नमः कूप्याय च वट्याय च नमो वृषाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च आद्याय च नमः शस्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षरणाय च नमः कपर्दिने च पुलस्पदे च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च दिवेष्ठ्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सौर्व्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपकुटमाडाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रन्दीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चनावत याते रुद्रशिवा तनुः शिवा विश्वाह भेषति शिवा रुद्रस्य भेषति रजानो व्रजीवसे इमागुं रुद्राय तपसे कृद्ने क्षरद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नदातुरं भृणानो रुद्रोतनो मयस्कृते क्षरद्वीराय नमसा विधेमते यच्छन्दयोश्चमरुराजदे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्धकं मान उक्षन्दमुदमान उक्षितं मानो वधेः पितरं मोतमातरं प्रजामानस्तनुवो रुद्ररीरिषः
मानस्तोकेन्द्रजयमान आयुषीमानो गोषमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितोऽवधेर्हविष्पन्दो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षतद्वीराय सुं नमस्मे ते अस्तु रक्षाचरो अधिजदेव ब्रूह्यथा च नश्चर्म यच्छद्विवरः आह सुहिश्रुतं गर्तसंयुवानं मृगन्न भीमपुहत्वग्रं मृडाजपित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भस्तनुष्वमेद्भस्तोकाय तनजाय मृडया मीष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुषं विधाय कृत्रिं वसार आचरपिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीरामुखाग्भिः सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषाकुं सहस्रजोतने वधन्वारिन्मसि अस्मिन्महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्चिदिगण्ठा आश्रवा अथः क्षमाचलाः नीलग्रीवाश्चिदिगण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासः कपर्दिनः ये अन्नेषु विद्यन्ति पात्रेषु प्रदोचनान् ये पथां प्रतिरक्षित ईलप्रदायुज्युतः ये तीर्थानि प्रचलन्ति सकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रजोतने वधन्वारिन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्ये सामन्नं वातो परिशमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशो रुद्रास्तेभ्यो नमस्ते नो व्रजन्तु तेजं विष्णो यश्च नो द्वेष्टितं भोजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योन्मुक्षीयमामृतात् ये ते सहस्रमयुतं पाशा मृत्यो मृत्याजहन्तवे तान् यज्ञस्य माजजा सर्वान् वयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि पीवसावसाथेजवो रक्षिद्रामन्दवो सर्गाः अवातिरतमृतान् विश्वारतेन मित्रारुणाशदेथे वस्त्रयुग्मं समर्पयामि ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यच्छारं पुरस्तात् आयुष्यवग्रं प्रतिपञ्चशुभ्रं यज्ञोपवीतं परमस्त्रैरः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान्धुरादृढानित्यपुष्टाङ्गरीषणीम् ईश्वरीं सर्वभूतानान्तामिहोपवेश्यं गन्धान् धारयामि अर्चत प्रार्चित प्रजमेधासो अर्चितार्चन्तपुत्रगा उदपुरन्नधृष्णर्चिता अक्षतां समर्पयामि आजनेति पराग्निदूर्वारोहन्तु पुष्पिणीः तदाश्च पुण्डरीकाणि रुद्रस्य गृहा इमे पुष्पाणि समर्पयामि नाम पूजां करिष्ये ॐ वामाजीर्मा ज्येष्ठाजीर्मा रौद्रीर्मा कालनीर्मा कलविकलनीर्मा बलविकलनीर्मा बलप्रमथिन्नीर्मा नवोन्मन्नीर्मा नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तभजं शुद्धं त्वामद्य परमेश्वर अरण्याभिवाहव्यासं मूर्त्यावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहनपरिवार सर्वालङ्कारभूषित श्रीसाम्बसदाशिवरुद्रां भूर्भुवस्वरोम् आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अप्रतीक्ष्णो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदवर्घ्यं वामदेवर्षि पङ्क्तिश्चिन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिः कुठारं मृगमभजवरोस्प्रसन्नोपहेशः नानालङ्कारदीप्तं सरसनिलयो व्याघ्रतन्मात्तवासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्रिरक्षः कोटिरकोटिघटितधुरिरोच्चष्करोत्तुङ्गमौलिः लं पृथिव्यात्मनेव गन्धं प्यामि आकाशात्मनेव पुष्पं प्यामि यं वायुवात्मनेव धूपं प्यामि क्षममृतात्मनेव नैवेद्यं प्यामि संसोमात्मनेव ताम्बूलं समर्पयामि गन्धारि पञ्चोपचारितं पूज्य सकलाराधनै स्वर्चितमस्तु द्वादशनामपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि महागणाधीश्वराय श्रीसाम्बसदाशिवरुद्राय नमः धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि
साध्यं त्रिवर्तसंयुक्तं वन्देना योजितं वजा दीपं ग्रहाण देवेशा त्रैलोक्यतमिरापः बुद्धिप्रस्फुरातवेदोपघ्नरतम्बम अशोकश्च मह्यमावः जीवनं च दिशो दिश दीपं दर्शयामि नैवेद्यार्थे ओं विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ठम् अमृती भव ऋतं त्वास्तेरपरिषन्त्यामि साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय महानैवेद्यार्थैनं नालिकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्मरति स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितां मध्ये मध्ये अमृतपानीयं समर्पयामि साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजनं करिष्ये ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कर्वेणाय नमो बलविकरणाय नमो नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः ओन्मनाय नमः घोरे अद्धो घोरे अद्धो घोरे घोरे अद्धः सर्वे अद्धो सर्वे अद्धो नमस्ते श्रीप्रभुतो सत्पुरुषादित्महे महादेवाय इंदोरुद्रस्वरूपात् ईशानप्रविग्रहणेश्वरसर्वभूतानां ब्रह्मादिपदब्रह्मादिपदब्रह्मादिपदे सुभाषों आशास्ते इंद्रमासौ मधुराशास्ते प्रजास्तनाशास्ते यादवनस्यामाशास्ते करान्देवस्यामाशास्ते भूलोहरिष्ठनमाशास्ते कुञ्जमाशास्ते रमेण हरिशाशास्ते पुरस्तात् तदस्मै देवासंतां वयमज्ञान्मानसाः सन्तभिरन्ता भयकभोज्यावहरति अजम्भदस्नातां भगवतरवां सेवन्ता नमो देवेभ्यः भवन्तेराभावनमो भवन्तेरोहस्ते भवन्तं दृष्ट्वाद्युश्च हास्तं भारयतां भवन् साम्प्रदायवर्गारोह भागनाधीश्वरो पूर्णमङ्गलनीरादैर्मन्दरसदापि रक्षां भारयामि ध्रुवन्ते राजा वृणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः राजाधिराजाय प्रसख्यसाखिने नमो भजं वै श्रवणाय कुम्भे समे कामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः परिजाप्त्यानन्तराय सर्वस्तोमोतिरात्रोत्तमः सर्वस्याप्त्यै सर्वस्यदित्यै सर्वमेव तेनाप्नोति सर्वं जरति यो वेदादौ स्वरः प्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रगतिरेरस्य यः परः स महेश्वरः साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सम्पान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापरुत्मात्मं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिण नमस्कारादि सर्वोपचार पूजा समर्पयामि पश्चात् प्रसन्न पूजां करिष्ये ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपदये नमः रुद्राय नमः शिवाय नमः प्रसन्न पूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नादाय नमः गणाधिपाय नमः धूम्रकेतुर्गणाध्यक्षाय भारन्द्रगदाय नमः महागणपतये नमः प्रसन्न पूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि यस्य स्मरत्यादरावोक्त्या पूजायज्ञक्रियादिषु न्यूनं सम्पूर्णतान्याथिभ्यो वन्देदमच्युताम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्णा यत्श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि
अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वर। ॐ इडादे बहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानिषगं सृषद्विश्वे देवास्सोक्तवाचः पृथिवीमातर्वामाहिं धीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाच बुद्ध्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजै पितरोरुवदन्तु। ॐ शान्तिः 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 हरिः ॐ।